हरि ओं नमस्कारः शुभसन्ध्या मित्राणि। अद्य वयम् आलोचयामः केन्द्रीयसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्री BEd एण्ट्रान्स् टेस्ट् कृते या पाठ्यखसडा अस्ति, सिलेबस् अस्ति, तस्य विषये। तर्हि आगच्छन्तु। तर्हि 2024 शिक्षावर्षे सिलेबस् तु परिवर्तनं जातं। पश्यन्तु, कड् विषये शिक्षाशास्त्री BEd ACQ P01। तर्हि पश्यन्तु, there will be one question paper which will have 75 question in Sanskrit only। अत्र स्पष्टमस्ति, प्रश्नपत्रे एव 75 पंचसप्तति प्रश्नाः भविष्यन्ति संस्कृतेन एव। All question will be based on subject specific knowledge। अत्र विषयम् एव आधारीकृत्य, संस्कृतम् आधारीकृत्य एव प्रश्नाः भविष्यन्ति। All question are compulsory। The question paper will be in Sanskrit। तर्हि प्रश्नपत्र एव संस्कृतेन आगमिष्यति। तर्हि पश्यन्तु, शिक्षाशास्त्री BEd पाठ्यखसडा अस्ति। प्रश्नपत्रं तु भागत्रयेन विभाजितं भविष्यति। सेक्शन 1, सेक्शन 2, सेक्शन 3। पश्यन्तु, सेक्शन 1 मध्ये प्रोफिशिएन्सी इन संस्कृत लैंग्वेज नाम संस्कृतभाषायामेव दक्षता, संस्कृतभाषा दक्षता इति वयं वदामः। तर्हि तत्र के विषयाः सन्ति? पश्यन्तु, शब्दरूपाणि, धातुरूपाणि, संधि, समास, के समासाः सन्ति? अव्ययीभाव, तत्पुरुष, द्वन्द्व, दिगु, कर्मधारय, नञ्, बहुव्रीहि। तथैव कारकम् आधारीकृत्य अपि प्रश्नाः भविष्यन्ति। कर्तृ कारक, कर्मकारक, करणकारक, संप्रदान, अपादान, अधिकरण। तथैव उपपद विभक्तयोः आधारीकृत्य अपि प्रश्नाः भविष्यन्ति। कृदन्त, अणिजन्त, शनन्त, तद्धितः, अपत्यर्थकः, मतु, बतु। तथैव प्रत्ययाः सन्ति, टाप्, इम्, इस्। तथैव वाच्यं, कर्तृवाच्यं, कर्मवाच्यं, भाववाच्यं। पुनः वर्तनीकता, अशुद्धिं। तर्हि सेक्शन मध्ये आगमिष्यति संस्कृतभाषा दक्षता सेक्शन 1। अनन्तरं सेक्शन 2 भवन्तः द्रष्टुं शक्नुवन्ति। अत्र संस्कृत लिटरेचर, संस्कृतसाहित्यम् आधारीकृत्य प्रश्नाः भविष्यन्ति। पश्यन्तु, वैदिकवाङ्मयं, ब्राह्मणानि, आरण्यकानि, उपनिषद, वेदान्त, दर्शनानि, पुराणानि, रामायणं, महाभारतं, महाकाव्यानि, कवि, नाटकं, गद्यं, पद्यं, चम्पू, आधुनिकरचनाः, रचनाकाराश्च। तर्हि संस्कृतसाहित्ये एते विषयाः सन्ति। पुनः सेक्शन 3 पश्यन्तु। सेक्शन 3 अत्र स्पष्टमस्ति, टीचिंग एप्टिट्यूड, शिक्षा उद्देश्यं, शिक्षकगुणाः, शिक्षणसिद्धान्ताः, अनुशासनं, शिक्षण अभिवृद्धि, कक्षाप्रबन्धनं, शिक्षकभूमिका, शिक्षण उद्देश्यानि, प्राचीनशिक्षा, शिक्षा मनोविज्ञान, शिक्षा इतिहास, शिक्षा दर्शनं, शिक्षा समाजशास्त्रं, समावेशित शिक्षा, शिक्षानीतयः। तर्हि के नीतयः सन्ति? शिक्षानीतयः 1968, 1986, 2022। तर्हि
एषा पाठ्यखसडा अस्ति शिक्षाशास्त्री BEd प्रवेशिका परीक्षा कृते 2024 तमवर्षे एव। न्यू सिलेबस् पश्यन्तु। अहं तु ग्रुप् मध्ये अपि प्रेषयिष्यामि। डिस्क्रिप्शन् मध्ये लिङ्क् अस्ति, भवन्तः लिङ्क् मध्ये गत्वा डौन्लोड् कर्तुं शक्नुवन्ति। अस्तु, मित्राणां सकाशात् शेर् कुर्वन्तु। अस्मिन् वर्षे 75 प्रश्नाः भविष्यन्ति। तत्र सेक्शन् 3 एव भविष्यन्ति। प्रोफिशियन्सि संस्कृत लैंग्वेज तथैव संस्कृत लिटरेचर, टीचिंग एप्टिट्यूड। अस्तु, स्क्रीन्शाट् अपि स्वीकर्तुं शक्नुवन्ति। डिस्क्रिप्शन् मध्ये लिङ्क् अस्ति, भवन्तः गच्छन्तु। तत्र करेण्ट् न्यूस् अस्ति, दृष्ट्वा एव आवेदनं कुर्वन्तु, प्रस्तुति अपि कुर्वन्तु। जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं। जय जगन्नाथ, जय माता रानी।